चतुर्थी विधाने आदौ कारकस्य विभागः अनन्तरं कारकादितरत्र कुत्र चतुर्थी भवति इति विषयः भवति। तत्र कारकविधायकानि नाम चतुर्थी विधानार्थं यत् कारकम् अपेक्षितं सम्प्रदानकारकं तस्मिन् अर्थे चतुर्थी भवति। सम्प्रदानसंज्ञाविधायकानि सूत्राणि तु बहूनि वर्तन्ते। तत्र आद्यं मुख्यञ्च अस्ति कर्मणा यमभिप्रैति ससम्प्रदानम् इति सूत्रम्। कर्मणा यमभिप्रैति ससम्प्रदानम् इति सूत्रम्। अनेन सूत्रेण सम्प्रदान इति संज्ञा विधीयते। सम्प्रदान इति संज्ञा कस्य भवति? दानस्य कर्मणा यमभिप्रैति सः सम्प्रदानसंज्ञः स्यात्। दानस्य कर्मणा यमभिप्रैति सः सम्प्रदानसंज्ञः स्यात्। दानक्रियायां कर्मणा कर्ता कर्म उद्दिश्य नाम कर्मणा यमभिप्रैति तस्य सम्प्रदानम् इति नामधेयं भवति इति एतस्य सूत्रस्य अर्थः। विवरणं बालमनोरमायां किमस्ति इति पश्यामः। अथ चतुर्थी विभक्तिः कर्मणा यम् अभिप्रैति इति। कर्मसंज्ञकेन गवादिद्रव्येण यम् अभिप्रैति शेषित्वेन अध्यवस्यति सः सम्प्रदानम् इत्यर्थः। शेषित्वं भोक्तृत्वं सम्प्रदीयते यस्मै तत् सम्प्रदानम् इत्यन्वर्थसंज्ञा एषा। ततश्च कस्याः क्रियायाः कर्मणा इत्याकाङ्क्षायां दानस्य इति गम्यते तदाह दानस्य इत्यादिना। देयद्रव्योद्देश्यं सम्प्रदानम् इति फलितं दानस्य इति किं? पयः नयति देवदत्तस्य। अत्र देवदत्तस्य पयोनयन उद्देश्यत्वेपि न सम्प्रदानत्वं पयसः दानकर्मत्वाभावात्। एतस्य सूत्रस्य अर्थनिर्णये भाष्यमतम् ईषदस्मात् भिन्नं वर्तते। अत्र तु वयं कौमुद्यां विद्यमानं पक्षं पठामः आदौ, अनन्तरम् अन्ये कथं किं वदन्ति इति पश्यामः। कौमुद्याम् उक्तस्य वाक्यस्य अर्थं बोधयति अत्र बालमनोरमायां। कर्मसंज्ञकेन गवादिद्रव्येण कर्मसंज्ञकाः ये सन्ति गवादयः विप्रायगां ददाति इति वाक्यं स्वीकृत्य तत्र निरूपयति इदं। गवादिद्रव्येण यमभिप्रैति अर्थात् शेषित्वेन अध्यवस्यति। शेषित्वं नाम किं? भोक्तृत्वम् इति वदति। शेषित्वं नाम किं वर्तते? भोक्तृत्वं। भोक्तृत्वेन अध्यवस्यति अर्थात् कर्म वर्तते गौः, तेन भोक्ता तस्य भोक्ता कर्मणः भोक्तृत्वेन यस्य विवक्षा तस्य सम्प्रदानम् इति नामधेयम्। अत्र भोक्ता कः अस्ति? विप्रायगां ददाति इति वाक्ये भोक्तृत्वेन कः विवक्षितः? विप्रः। अतः तस्य सम्प्रदानम् इति नामधेयम्। सम्प्रदीयते यस्मै तत् सम्प्रदानम् इत्यन्वर्थसंज्ञा एषा। एतावत्पर्यन्तम् अस्माभिः इदं ज्ञातमेव। लघ्वी संज्ञा महती संज्ञा इति। संज्ञा लघ्वी चेत् तत्र सामान्यतया तस्य अन्वर्थत्वं निरूपणं तत् किमपि न भवति। यदि संज्ञा महती भवति तर्हि तत्र अर्थं संज्ञामनुसृत्य भवति इति अन्वर्थसंज्ञा इति बोधयन्ति। तथा अत्रापि सम्प्रदानम् इति महती संज्ञा इति कारणेन अन्वर्थत्वम् अत्रापि अस्ति। अन्वर्थत्वं कथं? कः अर्थः तस्य शब्दस्य? संप्रदीयते यस्मै तत् सम्प्रदानम्। सम्यक् प्रदीयते इति तत् सम्प्रदानम् इति अन्वर्थसंज्ञा एषा। एवं निरूपयति। एवं निरूपणे एव मतभेदाः सन्ति। एतस्य आदौ विवरणं पश्यामः। ततश्च कस्याः क्रियायाः कर्मणा यमभिप्रैति इति उक्तं।
कस्याः क्रियायाः कर्मणा अर्थात् पतनक्रिया, गमनक्रिया, दानक्रिया, वदनक्रिया, बोधनक्रिया क्रियाः बह्व्यः सन्ति। कस्याः क्रियायाः कर्मणा उद्दिष्टं सम्प्रदानसंज्ञं भवति इति प्रश्नः। तदा समाधानं वदति दानस्य। दानस्य इति गम्यते तदाह दानस्य इत्यादिना मूले उक्तस्य अन्वयः दानस्य इत्यादिना देयद्रव्योद्देश्यं सम्प्रदानं देयं यदस्ति गौः अथवा पुस्तकम् अथवा लेखनी यत्किञ्चित् देयं तस्य तेन द्रव्येण उद्दिष्टं यद् तस्य सम्प्रदानम् इति नामधेयं भवति इति फलितम्। दानस्य इत्येव किमर्थम्? दानक्रियायाः कर्मणा उद्दिष्टम् इत्येव कृतः इति चेत् तदितरत्र न भवति। यथा पयो नयति देवदत्तस्य, अत्र नयनक्रिया वर्तते। नयनक्रियया उद्दिष्टः देवदत्तः, तस्य सम्प्रदानसंज्ञा न स्यात्। अतः दानस्य इति दानक्रियाविशेषत्वेन प्रतिपादिता इति। पयसः दानकर्मत्वाभावात् तस्य देवदत्तस्य सम्प्रदानसंज्ञा न भवति इति एतस्य अभिप्रायः। अत्र मतभेदः वर्तते इति खलु प्रागुक्तं। कः मतभेदः, अभिप्रायभेदः कः इति चेत् सम्प्रदानस्य या संज्ञा उक्ता, सम्प्रदानस्य या अन्वर्थसंज्ञा इयम् इति यन्निरूपितम् अत्र सम्प्रदीयते यस्मै इति, वस्तुतः तथा अर्थस्वीकारे भाष्ये आग्रहः नास्ति। अर्थात् एवमेव अर्थः स्वीकर्तव्यः, सम्प्रदीयते यस्मै तत्रैव सम्प्रदानम् इति तथैव स्वीकर्तव्यम् इति नास्ति नियमः। यद्यपि अयम् अर्थः वर्तते, परन्तु तथैव तस्मिन्नेव अर्थे सम्प्रदानसंज्ञा भवति इति नास्ति। किमर्थम् एवं वदति? बालाय कथां कथयति, शिष्याय फक्किकां व्याचष्टे, खण्डिकोपाध्यायः शिष्याय चपेटिकां ददाति, रजकाय वस्त्रं ददाति। एतेषु सर्वेष्वपि चतुर्थी दृश्यते। कथं खण्डिकोपाध्यायः शिष्याय चपेटिकां ददाति इति किञ्चित् वर्तते वाक्यं। श्रुतं वा इदं वाक्यं? खण्डिकोपाध्यायः शिष्याय चपेटिकां ददाति। एतेषु सम्यक् प्रदीयते इति वा, अथवा रजकाय वस्त्रं ददाति। सम्यक् प्रदीयते इत्यस्य कः अर्थः सिद्ध्यति इति? विप्रायकां ददाति इति वाक्यमस्ति खलु। तत्र एतावत् पर्यन्तं गौः यः ददाति, राजा वा अन्यः कश्चन कर्ता, तस्य स्वम् आसीत्, नाम तस्य स्वत्वं गवि वर्तते। गोः स्वामी राजा वा यः कर्ता वर्तते एतावत् पर्यन्तं सः आसीत्। परन्तु यदा विप्राय ददाति तदा किं भवति? एतस्य स्वत्वस्य निवृत्तिः। एतावत् पर्यन्तं गोः स्वामी विप्रः राजा वा अन्यः कश्चन आसीत्, तस्मिन् अधुना स्वामित्व अपकर्षणं यस्मै ददाति तत्र स्वामित्व आनयनं भवति। एवं वा न वा? एतावत् पर्यन्तम् अस्य समीपे विद्यमानं वस्तु, अतः वस्तु स्वत्वं भवति। अयं यः वर्तते तस्य स्वामी, तस्मिन् स्वामित्वं भवति। स्वस्वामिभावसम्बन्धः तयोः उभयोः भवति। एतावत् पर्यन्तं राजा गौः, अनयोः उभयोः स्वस्वामिभावसम्बन्धः। स्वामी वर्तते राजा, स्वत्वमस्ति गौः। अधुना यदा ददाति तदा किं भवति? एतस्य स्वत्वं स्वामित्वं च गच्छति, तस्य स्वामी अन्यः भवति, तस्य अयं स्व भवति। विप्राय ददाति चेत् विप्रम् उद्दिश्य ददाति, अतः विप्रः
तस्य गौः स्वामी भवति एवं गौः तस्य विप्रस्य स्वत्वं भवति। अवगतं वा न वा? स्पष्टमिदम्? धाधातोः अर्थः एतावता कः निष्पन्नः इति चेत् स्वस्वत्वनिवृत्ति परस्वत्व उपादानं। स्वस्वत्वनिवृत्तिः एतावत् पर्यन्तं गवि विद्यमानस्य स्वत्वस्य निवृत्तिः, परस्वत्व उपादानं विप्रस्वत्व विप्राय ददाति चेत् तस्य स्वं भवति गौः। अतः किम् अत्र विवक्षितं धाधातुना इति चेत् स्वस्वत्वनिवृत्तिः परस्वत्व उपादानार्थं यः व्यापारः कर्तव्यः सः धाधातोः अर्थः। एवं चेत् रजकाय वस्त्रं ददाति, खण्डिकोपाध्यायः शिष्याय चपेटिकां ददाति इति वाक्यानि यानि वर्तन्ते तेषु एतावत् पर्यन्तं चपेटिका एतस्य स्वत्वं वर्तते, अधुना तस्य स्वत्वं भवति इति अर्थः गम्यते वा? तत्र तादृशः अर्थः अस्ति वा चपेटिकां ददाति इति प्रयोगे? न। एवं रजकाय वस्त्रं ददाति इत्यत्र रजकः नाम यः वस्त्रस्य क्षालनं करोति, तत्रापि रजकम् उद्दिश्य ददाति, एतानि वस्त्राणि मम न अधुना आरभ्य तवैव भवन्ति इति वक्तुम् इच्छा वा? तत्र स्वत्वनिवृत्तिरस्ति वा? रजकस्वत्वोत्पादनं वर्तते वा? न। तत्रापि रजकाय वस्त्रं ददाति इति रजक इत्यस्य सम्प्रदानसंज्ञा न स्यात्, परन्तु तथा प्रयोगाः लोके दृश्यन्ते। अतः अत्र धाधातोः तादृशः एव अर्थः स्वीकर्तव्यः इति नास्ति नियमः इति भाष्यकार अभिप्रायः। तेनैव तथा प्रयोगः भाष्यकृतः प्रयोगः वर्तते अयं, खण्डिकोपाध्यायः शिष्याय चपेटिकां ददाति इति भाष्ये विद्यमानः प्रयोगः। तत्र तादृशः अर्थः स्वीकार्यः इति आग्रहः नास्ति इति कारणेनैव शिष्याय इति सम्प्रदानसंज्ञा शिष्यस्य तेन चतुर्थीं च उत्पाद्य वाक्यं प्रयुक्तं भाष्यकृता। अनेन किं ज्ञायते? किमनेन ज्ञायते? धाधातोः तादृशः एव अर्थः स्वीकर्तव्यः इत्यत्र नास्ति आग्रहः भाष्यकृते इति। अवगतम् इदम्? अतः सम्यक् प्रदीयते अस्मै इति सम्प्रदानमिति अन्वर्थसंज्ञा आदर्तव्या इति यः अभिप्रायः वर्तते सः न आदर्तव्यः। तेन किं भवति? रजकाय वस्त्रं ददाति इत्यादिषु रजकस्यापि सम्प्रदानसंज्ञा भवति। तादृशार्थस्वीकारे तु अत्र स्वत्वनिवृत्तिर्नास्ति इति कृत्वा सम्प्रदानसंज्ञा एव न स्यात्। परन्तु ये च एवं वदन्ति सम्यक् प्रदीयते अस्मै इति अन्वर्थसंज्ञा कारणात् स्वत्वनिवृत्तिः परस्वत्वोत्पादानं यत्र अस्ति तस्यैव सम्प्रदानसंज्ञा इति ये अङ्गीकुर्वन्ति तेषां मते तु रजकाय वस्त्रं ददाति इति वाक्यम् असाधु भवति। तत्र रजकस्य वस्त्रं ददाति इत्येव प्रयोगः योग्यः भवति। अवगतम्? स्पष्टं खलु? तेषाम् अभिप्रायः रजकस्य वस्त्रं ददाति इति षष्ट्यन्तेन भाव्यं, न तु रजकाय वस्त्रं ददाति इति। परन्तु यदा भाष्यकृतः अभिप्रायः गृहीतः तदा तु एवं अर्थस्वीकारे आग्रहाभावात् तत्रापि चतुर्थी सिद्ध्यति इति निरूपयन्ति नागेशभट्टः।
मञ्जूषायां च तथा शेखरे च तत्रापि प्रमाणं भाष्यकृतः वाक्यमेव प्रमाणम्। इदम् अवगतं सर्वैः? अन्यत् अतः तत्र सम्प्रदान इत्यस्य एवम् अर्थः स्वीकार्यः इति नास्ति नियमः। तेन किं भवति, अन्यत्रापि सम्प्रदानसंज्ञा सिद्ध्यति इति शेखरग्रन्थे अपि प्रतिपादितं। किं वदति तत्र, दानस्य इति दाधात्वर्थस्य इत्यर्थः। इदम् उपलक्षणं क्रियामात्रस्य। इदं नाम दाधात्वर्थस्य इति यदिदम् उक्तं तद् उपलक्षणं कस्य? क्रियामात्रस्य। क्रियामात्रस्य नाम केवलं दाधातुरेव न, अन्या या कापि क्रिया इति उपलक्षणं वर्तते। तेन किं वदति, बालाय कथां कथयति, शिष्याय पक्षिकां व्याचष्टे इत्यादिष्वपि दाधातोः प्रयोगाभावेपि सम्प्रदानसंज्ञा सिद्ध्यति कर्मणा उद्दिष्टम् इति कारणेन। तत्र तस्यां क्रियायां यत् कर्म, यथा बालाय कथां कथयति, अत्र कथनक्रियायां कर्म वर्तते कथा, ताम् उद्दिश्य सा कथा यमुद्दिश्य वर्तते, बालमुद्दिश्य अस्ति, अतः तस्य सम्प्रदानसंज्ञा सिद्धा। तेन बालाय कथां कथयति इति सिद्धम्। इति एतस्य सूत्रस्य अर्थः। अनन्तरं वर्तते चतुर्थी सम्प्रदाने विप्राय गां ददाति अनभिहिते इत्येव दीयते अस्मै दानीयो विप्रः क्रियया यमभिप्रैति सोऽपि सम्प्रदानं पत्येषेते। चतुर्थी सम्प्रदाने इति सूत्रस्य अर्थं पश्यामः। सम्प्रदाने अर्थे चतुर्थी विभक्ति भवति। अनभिहिते सम्प्रदाने, अभिहिते सम्प्रदाने तु प्रथमा एव। चतुर्थी सम्प्रदाने विप्राय इति विप्रमुद्दिश्य गां ददाति इत्यर्थः। अनभिहिते इत्येव अनुवर्तते। अनभिहिते इति अधिकारे विद्यमानत्वात् चतुर्थी सम्प्रदाने इति सूत्रस्य तस्य अनुवृत्तिर्वर्तते। दानीयः विप्रः इति दानोद्देश्यः, दानोद्देश्यः विप्रः। कृत्यल्युटो बहुलम्। अत्र अनभिहिते इति उक्तत्वात् विप्रस्य यद्यपि दानक्रियायां यत् कर्म तन्निरूपित उद्देश्यत्वं विप्रे अस्ति, तथापि विप्र इति सम्प्रदानसंज्ञकात् चतुर्थी विभक्तिर्न श्रूयते। कुतः? दानीयः इत्यत्र विद्यमानेन कृत्प्रत्ययेन सम्प्रदानस्य अभिधानात् अभिहिते तु प्रथमा एव भवति, अनभिहिते सम्प्रदाने एव चतुर्थी विधानाच्च अभिहिते सम्प्रदाने सम्प्रदानसंज्ञकात् विप्र इति शब्दात् प्रथमा एव। दानोद्देश्यः इत्यर्थः। कृत्यल्युटो बहुलम् इति बहुलग्रहणात् सम्प्रदाने अनीयर्। दानीय इति कृदन्तं रूपमिदम्। अत्र अनीयर् इति प्रत्ययः, अयञ्च कृत्प्रत्ययः कृत्यसंज्ञकः अपि। तस्य अनीयर् इति प्रत्ययस्य कृत् इत्यपि नामधेयं, कृत्य इत्यपि नामधेयं वर्तते। कृत्यसंज्ञकाः प्रत्ययाः 7 वर्तन्ते, तेषु अनीयर् इति एकः।
तव्यत् तव्य अनियर् यत् ण्यत् क्यप् केलिमर् इति एते वर्तन्ते कृत्यसंज्ञकाः प्रत्ययाः। एते सर्वेपि धातुभ्यः विधीयन्ते कर्मणि भावे च भवन्ति इति सामान्यतया तेषां प्रत्ययानाम् अर्थः निर्दिष्टः। परन्तु कृत्यल्युटो बहुलम् इति सूत्रे कृत्यप्रत्ययाः ल्युट् प्रत्ययश्च बहुलं भवति इति उक्तत्वात् तेषां कृत्यप्रत्ययानाम् अर्थे अपि बाहुल्यं दृश्यते। अर्थात् क्वचित् उक्ते अर्थे बहुलशब्दस्य अर्थः तु पूर्वं ज्ञातः एव। क्वचित् प्रवृत्तिः, क्वचित् अप्रवृत्तिः, क्वचित् विभाषा, क्वचित् अन्यदेव। यत् कार्यमुक्तं तत् क्वचित् प्रवर्तते नित्यं, क्वचित् अप्रवृत्तिः, क्वचित् तस्य कार्यस्य प्रवृत्तिरेव नास्ति। केषुचित् प्रदेशेषु उक्तस्य कार्यस्य नित्यं प्रवृत्तिः, केषुचित् प्रदेशेषु अप्रवृत्तिः नित्यं, केषुचित् प्रदेशेषु नाम केषुचित् उदाहरणेषु प्रवर्तते न प्रवर्तते इति उभयं, केषुचित् उदाहरणेषु उक्तात् अन्यदेव किञ्चित् प्रवर्तते इति बहुलस्य स्वरूपम् इदं व्याख्यातृभिः निरूपितम्। अतः कृत्यप्रत्ययाः बहुलं भवन्ति इति उक्तत्वात् केषुचित् उदाहरणेषु कृत्यप्रत्ययानां ये अर्थाः उक्ताः तदितरत्रापि तदितरेष्वपि अर्थेषु भावार्थे कर्मार्थे च कृत्यप्रत्ययाः विहिताः। बहुलम् इति उक्तत्वात् इदं बाहुल्यं प्रक्रियायामपि सम्भवति अर्थेऽपि सम्भवति इति हेतुना अर्थे अत्र बाहुल्यं स्वीकुर्वन्ति। तेन किं भवति, उक्ताद् अन्यस्मिन्नपि अर्थे कृत्यसंज्ञकः प्रत्ययः भवति। तेन अत्र दानीय इत्यत्र यः अनीयर् प्रत्ययः सः भावार्थे वा कर्मार्थे वा न अपि तु सम्प्रदानीयर्थे विधीयते। तेन दानीयः इति निष्पन्नम्। तत्र सम्प्रदानस्य अनीयर् प्रत्ययेन अभिधानात् सम्प्रदानसंज्ञकात् विप्र इति शब्दात् पुनः चतुर्थी सम्प्रदाने इति चतुर्थी विभक्तिर्न भवति। तेन कृता सम्प्रदानस्य विप्रस्य अभिहितत्वात् न चतुर्थी इति भावः। तेन कृता नाम अनीयर् इति कृत्प्रत्ययेन सम्प्रदानस्य अभिधानात् सम्प्रदानसंज्ञकात् विप्र इत्यस्मात् चतुर्थी न भवति। ननु दानक्रियाकर्मोद्देश्यस्यैव सम्प्रदानत्वे पत्येषेते इत्यत्र अकर्मकशयनक्रिया उद्देश्यस्य पत्युः कथं सम्प्रदानत्वम् इत्याशङ्कायां क्रियाग्रहणमपि कर्तव्यम् इति वार्तिकं प्रवृत्तं तदेतदर्थतः सङ्गृह्णाति इति वार्तिकस्य आरम्भप्रकारम् अत्र अवतारयति पत्येषेते इति उदाहरणपुरस्सरम्। इतः आरभ्य पुनः वयं श्वः पठिष्यामः।